ओम नारायण पंचामृतदळे स्नानपयामि स्नानपयामि स्नानपया। ओम गणनात्वा गणपति हामये प्रियनात्वा प्रियपते हामये निधिनात्वा निधिपते हामये वसो मम गणपते गणपते आवाहयामि गणपते आसन नमो पादे पादासन वंदे नमो पुष्पाय नमो धूपार्थ नमो दीपार्थ नमो धूप दीप नैवेद्यम अर्थे अंशमनांसरा। ओम गणपते आसन गंध पुष्प धूप दीप नैवेद्यम अर्थे अंतमनाय। ओम गणपते आवाहयामि गणपते स्नानपयामि स्नानपयामि स्नानपया। ओम त्र्यंबको ददामहे पुष्टिवर्धनं वर्धनानि अरुकवर्धनानि महारुद्राय रुद्रदेवतामावाहयामि रुद्रदेवतामं आसन नमो पादे पादार्थ नमो वंदे नमो पुष्पाय नमो धूपार्थ नमो दीपार्थ नमो धूप दीप नैवेद्यमर्थे अंतमनाय रुद्रदेवतामावाहयामि रुद्रदेवतामं पंचामृत स्नापया। ओम तिष्ठपुरुषी हिंसपेशी भयमातनुपस्थितं दधिसत्यं मत्सत्यं शारदा दिव्ये मावामि शारदा दिव्यं आसन नमो पादे पादार्थ नमो गंधे नमो पुष्पाय नमो धूपार्थ नमो दीपार्थ नमो पंचामृतदळे।